संक्रन्दनेनानिमिखेण जिष्णुना जितकारेण दुश्चवनेन जिष्णुना तदिन्द्रेण जायत तत्साधवञ्जोधो नर इकुहस्तेन वृषणा स इकुहस्ते ॐ विष्णोर्विष्टाय स्वाहाय अनुरवधर्मां सुतमन्दिरेण बुद्धदिनात्मकप्रभावविष्टाकर्मदेवतारोहिणं शुद्धप्रियायं वज्रनिधारपतारिणो विशेषमानस्य जन्मनिर्वाणप्रभावारिणो वेदोज्ञानिबन्धनपूर्वकं चतुर्वर्गो धर्मं अवधुबलावधुवल्लिभक्तार्थी जयजितोहरिष्ठसंसन्वे जयजितोहसुभदेवाघेशन्विधेरत्कर्मणि शुभं भवत् त्रिगोत्राणि सहसागाः पानो वीरः शतमन्युरिन्द्रः दुष्ट्यवनः प्रीतनाकाडयुधियुष्माकघोषेना अवत्प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणाज्ञः पुरमेतुसोमः देवसेनानामभिभञ्जतेनां जयन्तेनां मरुतो जन्तुमगरम् इन्द्रस्य कृष्णवरुणस्य राज्य आदित्यानां मरुताग्मुसर्गपुरम् महामनसां भुवर्ज्यमानां घोको देवानां जयतामुदस्थात् उद्धरेभयमघवन्नायुधान् सुर्वाणां मामकानां वनाद्भुषि उद्रहन् वाजिनां निद्रथानां जयतां जन्तु घोखाः अस्माकमिन्द्रः सभृते कुर्वदेकुस्माकं जातिकवस्ताज्ययन्तु अस्माकं वीरा उत्तरे भवन्तु अस्मान् उदेवा अवताहवेतु अमीकाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यपरेः अभिपरेः निर्दहरत्सु शोकैरन्धेनामितरास्तमसा सचन्ताम् आनन्दस्यायो ओषेबलङ्गन्नाशै गुरुमदेवताम् अनन्दमेयं रारभक्त्यन्ताधिकरङ्गातमसुध्यादिविनिवम् ॐ बुद्धिविद्वानुमानुमानित्यं विष्णावृताम् तं च नारायणं महादेवी पवित्रो मातरं लोनि आधारभूते भवापनाय नमः ॐ वामेनं गुरुभ्यो परमगुरुभ्यो नमः पराशरगुरुभ्यो नमः परमेष्टि गुरुभ्यो नमः ॐ गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परं ब्रह्मं तस्मै श्री गुरवे नमः ॐ अखण्डमण्डलाकारं व्याप्तजेन चराचरं तत्पादं दर्शितं येन तस्मै श्री गुरवे नमः मन्त्रमूलं गुरुवाक्यं पूजामूलं गुरुमूर्ति ध्यानमूलं गुरुपादं मोक्षमूलं गुरुकृपा ॐ नमस्ते गुरुदेवाय सर्वसिद्धिपराय सर्वमङ्गलरूपाय सर्वानन्दविधाय ॐ ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं ससर्वस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदे साक्षिरूपं भवातीतं त्रिगुणरहितं वन्दे गुरुं नमामि संसारदावानललितलोक प्राणयकारुण्यघनघनतं प्राप्तसकल्याणमृतमवश्यं वन्दे श्रीगुरुचरणरविन्दं वन्दे श्रीगुरुचरणरविन्दं वन्दे
पुनरन्वय